विश्वात्मप्रार्थनं ॐ यो भूतं च भव्यं च सर्वं यश्चाधितिष्ठति स्वर्यस्य च केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः ओ यस्य भूमिः प्रमा अन्तरिक्षमुतोदरं दिवं यश्चक्रे मूर्धानं तस्मै ज्येष्ठाय ब्रह्मणे नमः ॐ यस्य सूर्यश्चक्षुः चन्द्रमाश्च पुनर्नवः अग्निं यश्चक्र आस्यं तस्मै ज्येष्ठाय ब्रह्मणे नमः ॐ यस्य वातः प्राणाभानौ चक्षुरङ्गिरसो भवन् दिशो यश्चक्रे प्रज्ञानीः తస్మై జ్యేష్టాయ బ్రహ్మణి నమ అథర్వవేదము పది ఎనిమిది ఒకటి పది ఏడు ముప్పై రెండు ముప్పై మూడు ముప్పై నాలుగు